ओम नमो भगवते वासुदेवाय। अथ दशमस्कन्धः प्रथमोऽध्यायः। राजोवाच कथितो वंशविस्तारो भवता सोमसूर्ययोः राज्ञां चोभयवंशीयानां चरितं परमाद्भुतं यदोश्च धर्मशीलस्य नितरां मुनिसत्तम तत्रांशेनावतीर्णस्य विष्णोर्वीर्याणि शंसनः अवतीर्ययदोर्वंशे भगवान् भूतभावनः कृतवान् यानि विश्वात्मा तानि नोवद विस्तरात् निवृत्ततर्षैरुपगीयमानाद् भवौषधात् श्रोत्रमनोभिरामात् क उत्तमश्लोकगुणानुवादात् पुमान् विरज्येत विना पशुघ्नात् पितामहा मे समरे मरञ्जयैः देवव्रताद्यातिरथैस्तिमिङ्गिलैः दुरत्ययं कौरवसैन्यसागरं कृत्वातरन् वत्सपदं स्म यत्प्लवाः द्रौण्यस्त्रविप्लुष्टमिदं मदङ्गं सन्तानबीजं कुरु पाण्डवानां जुकोपकुक्षिं गत आत्तचक्रो मातुश्च मेयः शरणं गतायाः वीर्याणि तस्याखिलदेहभाजाम् अन्तर्बहिः पूरुषकालरूपैः प्रयच्छतो मृत्युमुतामृतं च मायामनुष्यस्य वदस्व विद्वन् रोहिण्यास्तनयः प्रोक्तो रामः सङ्घर्षणस्त्वया देवक्या गर्भसम्बन्धः कुतो देहान्तरं विना कस्मान्मुकुन्दो भगवान् पितुर्गेहाद्व्रजं गतः क्व वा संज्ञादिभिः सार्धं कृतवान् सात्वतां पतिः व्रजे वसन् किमकरोन्मधुपुज्यां च केशवः भ्रातरं चावधीत् कंसं मातुरद्धातदर्हणं देहं मानुषमाश्रित्य कतिवर्षाणि वृष्णिभिः यदुपुज्यां सहावात्सीत् पत्न्यः कत्यभवन् प्रभोः एतदन्यच्च सर्वं मे मुने कृष्णविचेष्टितं वक्तुमर्हसि सर्वज्ञ श्रद्धधानाय विस्तृतं नैषाति दुःसहाक्षुन्मां त्यक्तोदमपि बाधते पिबन्तं त्वन्मुखाम्भोजच्युतं हरिकथामृतं सूत उवाच एवं निशम्य भृगुनन्दनसाधुवादं वैयासकिः स भगवानथ विष्णुरातं प्रत्यर्च्य कृष्णचरितं कलिकल्मषघ्नं व्याहर्तुमारभत भागवतप्रधानः श्रीशुक उवाच सम्यग्व्यवसिता बुद्धिः तव राजर्षिसत्तम वासुदेवकथायां ते यज्जाता नैष्ठिकीरतिः वासुदेवकथाप्रश्नः पुरुषां स्त्रीन् पुनातिः वक्तारं पृच्छकं श्रोतृन् तत्पादसलिलं यथा भूमिः दृप्तनृपव्याजदैत्यानीकशतायुतैः आक्रान्ता भूरिभारेण ब्रह्माणं शरणं ययौ गौर्भूत्वाश्रुमुखी खिन्ना क्रन्दन्ती करुणं विभोः उपस्थितान्तिके तस्मै व्यसनं स्वमवोचत ब्रह्मा तदुपधार्याथ सह देवैस्तया सह जगाम सत्रिनयनस्तीरं क्षीरपयोनिधेः तत्र गत्वा जगन्नाथं देवदेवं वृषाकपिं पुरुषं पुरुषसूक्तेन उपतस्थे समाहितः गिरं समाधौ गगने समीरितां निशम्य वेधास्त्रदशानुवाचः गां पौरुषीं मे शृणुतामराः पुनः विधीयतामाशु तथैव मा चिरम् पुरैव पुंसावधृतो धराज्वरो भवद्भिः अंशैर्यदुषूपजन्यतां स यावदुर्व्याभरमीश्वरेश्वरः स्वकालशक्त्या क्षपयंश्चरेद्भुवि वसुदेवगृहे साक्षाद्भगवान् पुरुषः परः जनिष्यते तत्प्रियार्थं संभवन्तु सुरस्त्रियः वासुदेवकलानन्तः
सहस्रवदनः स्वराड् अग्रतो भविता देवो हरेः प्रियचिकीर्षया विष्णोर्माया भगवती यया सम्मोहितं जगत् आदिष्टा प्रभुणांशेन कार्यार्थे संभविष्यति। श्रीशुक उवाच इत्यादिश्यामरगणान् प्रजापतिपतिर्विभुः आश्वास्य च महीं गीर्भिः स्वधाम परमं ययौ। शूरसेनो यदुपतिर्मथुरामावसन्पुरीं माथुरान् शूरसेनांश्च विषयान् बुभुजे पुरा। राजधानी ततः साभूत् सर्वयादवभूभुजां मथुरा भगवान् यत्र नित्यं सन्निहितो हरिः। तस्यां तु कर्हिचिच्छौरिः वसुदेवः कृतोद्वहः देवक्या सूर्यया सार्धं प्रयाणे रथमारुहत। उग्रसेन सुतः कंसः स्वसुः प्रियचिकीर्षया रश्मीन्हयानां जग्राह रौक्मै रथशतैर्वृतः। चतुःशतं पारिबर्हं गजानां हेममालिनाम् अश्वानामयुतं सार्धं रथानां च त्रिषट्शतम्। दासीनां सुकुमारीणां द्वे शते समलङ्कृते दुहित्रे देवकः प्रादादियाने दुहितृवत्सलः। शङ्खतूर्यमृदङ्गाश्च नेदुर्दुन्दुभयः समं प्रयाणप्रक्रमे तावद्वरवध्वोः सुमङ्गलम्। पथि प्रग्रहिणं कंसम् आभाष्याः शरीरवाक् अस्यास्त्वामष्टमो गर्भो हन्ता यां वहसे अबुधा। इत्युक्तः स खलः पापो भोजानां कुलपांसनः भगिनीं हन्तुमारब्धः खड्गपाणिः कचे गृहीत्। तं जुगुप्सितकर्माणं नृशंसं निरपत्रपं वसुदेवो महाभाग उवाच परिसान्त्वयन्। वसुदेव उवाच श्लाघनीयगुणः शूरैः भवान् भोजयशस्करः स कथं भगिनीं हन्यात् स्त्रियमुद्वाहपर्वणि। मृत्युर्जन्मवतां वीर देहेन सह जायते अद्य वाब्दशतान्ते वा मृत्युर्वै प्राणिनां ध्रुवः। देहे पञ्चत्वमापन्ने देही कर्मानुगोवशः देहान्तरमनुप्राप्य प्राक्तनं त्यजते वपुः। व्रजं स्तिष्ठन् पदैकेन यथैवैकेन गच्छति यथा तृणजलूकैवं देही कर्मगतिं गतः। स्वप्ने यथा पश्यति देहमीदृशं मनोरथेनाभिनिविष्टचेतनः दृष्टश्रुताभ्यां मनसानुचिन्तयन् प्रपद्यते तत् किमपि ह्यपस्मृतिः। यतो यतो धावति दैवचोदितं मनोविकारात्मकमापपञ्जसु गुणेषु मायारचितेषु देह्यसौ प्रपद्यमानः सह तेन जायते। ज्योतिर्यथैवोदगपार्थिवेष्वद समीरवेगानुगतं विभाव्यते एवं स्वमायारचितेष्वसौ पुमान् गुणेषु रागानुगतो विमुह्यति। तस्मान्न कस्यचिद्रोहमाचरेत् स तथाविध आत्मनः क्षेममन्विच्छन् द्रोग्धुर्वै परतो भयम्। एषा तवानुजा बाला कृपणा पुत्रिकोपमा हन्तुं नार्हसि कल्याणीमिमां त्वं दीनवत्सलः। श्रीशुक उवाच एवं ससामभिर्भेदैः बोध्यमानोऽपि दारुणः न न्यवर्तत कौरव्य पुरुषादाननुव्रतः। निर्बन्धं तस्य तं ज्ञात्वा विचिन्त्यानकदुन्दुभिः प्राप्तं कालं प्रतिव्योढुम् इदं तत्रान्वपद्यत। मृत्युः बुद्धिमतापोह्यो यावद्बुद्धिबलोदयं यद्यसौ न निवर्तेत नापराधोऽस्ति देहिनः। प्रदाय मृत्यवे पुत्रान्मोचये कृपणामिमां सुतामे यदि जायेरन् मृत्युर्वा न म्रियेत चेत् विपर्ययो वा किं न स्यात् गतिर्धातुर्दुरत्यया उपस्थितो निवर्तेत निवृत्तः पुनरापतेत्।
अग्नेर्यथा दारु वियोग योगयोः अदृष्टतोऽन्यन्न निमित्तमस्ति एवं हि जन्तोरपि दुर्विभाव्यः शरीरसंयोग वियोग हेतुः एवं विमृश्य तं पापं यावदात्मनिदर्शनं पूजयामास वै शौरिः बहुमानपुरःसरं प्रसन्नवदनाम्भोजो नृशंसं निरपत्रपं मनसा दूयमानेन विहसन्निदमब्रवीत् वसुदेव उवाच नह्यस्यास्ते भयं सौम्य यद्वागाः शरीरिणी पुत्रान् समर्पयिष्येऽस्य यतस्ते भयमुत्थितम् श्रीशुक उवाच स्वसुर्वधान्निववृते कंसस्तद्वाक्यसारवित् वसुदेवोऽपि तं प्रीतः प्रशस्य प्राविशद्गृहम् अथ काल उपावृत्ते देवकी सर्वदेवता पुत्रान् प्रसुषुवे चाष्टौ कन्यां चैवानुवत्सरम् कीर्तिमन्तं प्रथमजं कंसायानकदुन्दुभिः अर्पयामास कृच्छ्रेण सोनृतादतिविह्वलः किं दुःसहं नु साधूनां विदुषां किमपेक्षितं किमकार्यं कदरियाणां दुस्त्यजं किं धृतात्मनां दृष्ट्वा समत्वं तच्छौरेः सत्ये चैव व्यवस्थितिं कंसस्तुष्टमनाराजन् प्रहसन्निदमब्रवीत् प्रतियातु कुमारोऽयं नह्यस्मादस्ति मे भयम् अष्टमाद्युवयोर्गर्भान् मृत्युर्मे विहितः किल तथेति सुतमादाय ययावानकदुन्दुभिः नाभ्यनन्दत तद्वाक्यम् असतो विजितात्मनः नन्दाद्या ये व्रजे गोपा याश्चामीषां च योषितः वृष्णयो वसुदेवाद्या देवक्याद्या यदुस्त्रियः सर्वे वै देवता प्राया उभयोरपि भारत ज्ञातयो बन्धुसुहृदो ये च कंसमनुव्रताः एतत् कंसाय भगवान् शशंसाभ्येत्य नारदः भूमेर्भारायमाणानां दैत्यानां च वधोद्यमम् ऋषेर्विनिर्गमे कंसो यदून्मत्वा सुरानिति देवक्या गर्भसम्भूतं विष्णुं च स्ववधं प्रति देवकीं वसुदेवं च निगृह्य निगडैर्गृहे जातं जातमहन् पुत्रं तयोः अजनशङ्कया मातरं पितरं भ्रातॄन् सर्वांश्च सुहृदस्तथा घ्नन्दिह्यसुतृपोलुब्धा राजानः प्रायशो भुवि आत्मानमिह सञ्जातं जानन् प्राग्विष्णुना हतं महासुरं कालनेमिं यदुभिः स व्यरुध्यत उग्रसेनं च पितरं यदुभोजान्धकाधिपं स्वयं निगृह्य बुभुजे शूरसेनान् महाबलः श्रीहरये नमः इति श्रीमद्भागवते महापुराणे दशमस्कन्धे पूर्वार्धे श्रीकृष्णावतारोपक्रमे प्रथमोऽध्यायः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द